पात्राणां लक्षणं चैव पात्रस्थापननिर्णय शुद्धि पंचमकाराणां या वामे परिकीर्तिता पात्राणां ग्रहणं चैव तिरस्करणी पूजनम् अन्तर्यागविधानं च वैश्वदेवनिरूपणम् बहिर्यागविधानं च देवतापीठनिर्णय सर्वयन्त्रप्रतिष्ठा च सापि भेदद्वयात्मिका इष्टदेवस्थापनार्थ प्रथमं यन्त्रपूजनम् वश्याद्यनेक कार्येषु यानि यन्त्राणि सन्ति तेषां चैव प्रतिष्ठा च यन्त्रसिद्धिकरं यत् अनेकविध पूजाया भेदलक्षणवर्णनम् शंख घंटा पूजनं च तन्माहात्म्यनिरूपणम् उपासना प्रभेदेन भस्म रुद्राक्षधारणम् गोपीचन्दन माहात्म्यं तुलसी काष्ठधारणम् निर्णयश्चैव सम्प्रोक्तो यावाहन विसर्जने आसनस्य च ध्यानस्य तथा पाद्यार्घ्यनिर्णयः विधिराचमनीयस्य मधुपर्कस्य निर्णयः वस्त्रस्य चोपवीतस्य तथालङ्करणस्य च गन्धाक्षतानां पुष्पाणां पत्राणां च विनिर्णयः धूपदीपविधानं च नैवेद्यस्य विनिर्णयः।